श्री नवग्रह पीडाहर स्तोत्र सिंदूरारुण रक्तांगः कर्णांतायतलोचनः सहस्र किरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजा परायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्र सद्भाव संपन्नो रुद्र ध्याने कमनसः ग्रह पीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छ विदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रह पीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्णः लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुण रक्तांगः कर्णांतायतलोचनः सहस्र किरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजा परायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्र सद्भाव संपन्नो रुद्र ध्याने कमनसः ग्रह पीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छ विदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः
सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्ण लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्ण लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च
करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोऽतीव विस्तीर्ण लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो
रुद्रार्चन परायणः रुद्र सद्भाव संपन्नो रुद्र ध्यानैकमनसः ग्रह पीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्ण लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्र सद्भाव संपन्नो रुद्र ध्यानैकमनसः ग्रहपीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान्
सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्णं लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो यम्रताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्णं लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः
करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्र सद्भाव संपन्नो रुद्र ध्याने कमनसः ग्रह पीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छ विदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्ण लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्र सद्भाव संपन्नो रुद्र ध्याने कमनसः ग्रहपीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छ विदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा
हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्णः लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्रसद्भावसम्पन्नो रुद्रध्याने कमनसः ग्रहपीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतो विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रहशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्णः लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो
महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्ति ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चन परायणः रुद्रसद्भाव संपन्नो रुद्रध्याने कमनसः ग्रहपीडा भयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिल्लाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहो ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोत्तीव विस्तीर्ण लोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्टाकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः।